अपि च दृष्टः सप्रेम देव्या किमिदमिति भयात् संभ्रमात् चासुरीभिः शान्तान्तस्तत्त्वसारैः सकरुणमृषिर्भिर्विष्णुना सस्मितेन आकृष्यास्त्रं सकर्वैरुपशमित बधू संभ्रमैर्दैत्यवीरैः सानन्दं देवताभिर्मयपुरदहने धूर्जटिः पातु युष्मान्। अन्वयः मयपुरदहने मयपुरदहने देव्या सप्रेम दृष्टः आसुरीभिः किमिदमिति भयात् संभ्रमात् दृष्टः शान्तान्तस्तत्त्वसारैः शान्तान्तस्तत्त्वसारैः ऋषिभिः दृष्टः विष्णुना सस्मितेन उपशमित वधू संभ्रमैः उपशमित वधू संभ्रमैः सगर्वैः दैत्यवीरैः अस्त्रम् आकृष्य दृष्टः देवताभिः च सानन्दं दृष्टः धूर्जटिः युष्मान् पातु। व्याख्या हरेः स्तुति मुक्त्वा
हरस्यापि स्तुतिमाह। मयपुरेति मयपुरदहने मयेन निर्मितानि पुराणी मयपुराणी। तेषां दहनम् तस्मिन् मयपुरदहने त्रिपुरविनाशकाले देव्या पार्वत्या सप्रेम प्रेमणा सहितम सप्रेम अनुराग पुरःसरम दृष्टा। मम वल्लभ एव एतत् त्रिपुर मेकेन एतत् त्रिपुर मेकेन बाणेन विनाशयितुं शक्तः विनाशयितुं शक्तः इति स प्रेमावलोकने हेतु। दृष्ट इति इति क्रियापदम सर्वत्र वाक्ये
योज्यम। आसुरीभिः असुरस्त्रीभिः किमिदमिति अहः क्षणेनैवेतत् क्षणेन एव एतत् त्रिपुरमभेद्यमपि त्रिपुरम् अभेद्य अपि अकाले शिवेन विनाशितमिति भयात् शिवेन विनाशितमिति भयात् भीतेः संभ्रमात् उद्वेगाच्च दृष्टः। वराकोऽयं वृथैव जगदीशेन वराकोऽयं वृथैव जगदीशेन समूलमुन्मूलित समूलम उन्मूलित इति करुणायाम हेतुः विष्णुना कृष्णेन सस्मितम् ईषद् भाष्यपूर्वकम् दृष्टः। शिवेन भुवो भारं लघुकृत्वा ममैव कार्यं सम्पाद्यते इति भाष्ये हेतु।
उपशमित बधू संभ्रमैः उपशमिता आश्वासिता बधूना स्वभार्याणाम् संभ्रमाः उद्वेगाः यैस्ते तैः उपशमित बधू संभ्रमैः सगर्वैः साहंकारैः दैत्यवीरैः दैत्यशूरैः अस्त्रम् आयुधम् आकृष्य विकृष्य दृष्टः प्रिय माँ भैसीः मयि स्थिते कस्य शक्तिरस्ति यस्त्रिपुरम् विनाशये दित्याकारकाश्वासने नेत्यर्थः दित्याकारकाश्वासने नेत्यर्थः देवताभिः इंद्रादिभिर्देवगणैः सानंदम सहर्षम दृष्टः त्रिपुर विनष्टे जगन्निष्टकंटकम जगन्निष्कंटकम
जातमिति हर्षे हेतु। धूर्जटिः सदाशिवः युष्मान् सदस्यान् पातु अवतु। अत्र श्रृंगार भयानकाश्चर्य शांतहास्य वीररसानां धूर्जटि विषयक रताभंगत्वात् रसवदलंकारः अत्र सानंदमिति हर्षाख्यभावस्य तत्रैवांगत्वात् प्रेयोऽलंकारोऽपि सर्गधरावृत्तम्। तल्लक्षणम् म्रभ्रैर्यानां त्रयेण त्रिमुनि यतियुता सर्गधरा कीर्तितेयम्। एक बार श्लोक दोहरा देते हैं। दृष्टः सप्रेम देव्या किमिदमिति भयात् संभ्रमाच्चासुरीभिः शान्तान्तस्तत्त्वसारैः सकरुणमृषिभिर्विष्णुना सस्मितेन आकृष्यास्त्रं सगर्वै रूपशमितबधू संभ्रमैर्दैत्यवीरैः सानन्दं देवताभिः मयपुरदहने दुर्जटी पातु युष्मान्। दुर्जटिः पातु युष्मान्। अन्वय मिला लीजिए एक बार। मयपुर दहने देव्या सप्रेम दृष्टः आसुरीभिः किमिदमिति भयात् संभ्रमात् दृष्टः शान्तान्तस्तत्त्वसारैः ऋषिभिः दृष्टः विष्णुना सस्मितेन उपशमितबधू संभ्रमैः सगर्वैः दैत्यवीरैः अस्त्रम् आकृष्य दृष्टः देवताभिः च सानन्दं दृष्टः। धूर्जटिः युष्मान् पातु। अब एक बार
सरसरी निगाह से व्याख्या मिलावे। हरेः स्तुति मुक्त्वा हरस्यापि स्तुतिमाह मयपुरेति। मयपुरदहने मयेन निर्मितानि पुराणि मयपुराणि तेषां दहनं तस्मिन् मयपुरदहने त्रिपुरविनाशकाले देव्या पार्वत्या सप्रेम प्रेम्णा सहितं सप्रेम अनुरागपुरस्सरं दृष्टः। मम वल्लभ एव एतत् त्रिपुरं मेकेन बाणेन विनाशयितुं शक्तः इति सप्रेमावलोकने हेतुः। दृष्ट इति क्रियापदं सर्वत्र वाक्ये योज्यम्। असुरीभिः असुरस्त्रीभिः किमिदमिति अहह क्षणेनैवेतत् त्रिपुरमभेद्यमपि अकाले शिवेन विनाशमिति विनाशितमिति भयात् भीतेः संभ्रमात् उद्वेगाच्च दृष्टः। शान्तान्तस्तत्त्वसारैः शान्तमन्तः तेषां ते शान्तान्तास्ते च ते तत्त्वसाराः शान्तान्तस्तत्त्वसारास्तैः शान्तान्तस्तत्त्वसारैः उपशमितमितान्तःकरणब्रह्मज्ञानयुक्तैः ऋषिभिः वसिष्ठादिभिः सकरुणं करुणया सहितो यथा स्यात् तथा सकरुणं हृदयं दृष्टः सदयं दृष्टः सकरुणं सदयं दृष्टः। वराकोऽयं वृथैव जगदीशेन समूल मुन्मूलित इति करुणायां हेतुः। विष्णुना कृष्णेन सस्मितम् ईषत् हास्यपूर्वकं दृष्टः। शिवेन भुवो भारं लघु कृत्वा ममैव कार्यं सम्पाद्यते इति हास्ये हेतुः। उपशमित बधू संभ्रमैः उपशमिता आश्वासिता बधूना स्वभार्याणां संभ्रमाः उद्वेगाः यैस्ते तैः उपशमित बधू संभ्रमैः सगर्वैः साहंकारैः दैत्यवीरैः दैत्यशूरैः अस्त्रम् आयुधम् आकृष्य विकृष्य दृष्टः। प्रिये मा भैषीः मयि स्थिते कस्य शक्तिरस्ति यस्त्रिपुरं विनाशयेदित्याकारकाश्वासनेनेत्यर्थः।
देवताभिः इन्द्रादिभिर्देवगणैः सानन्दं सहर्षं दृष्टः। त्रिपुरविनष्टे जगन्निष्कण्टकं जातमिति हर्षे हेतुः। धूर्जटिः सदाशिवः युष्मान् सदस्यान् पातु अवतु। अत्र शृंगार भयानकाश्चर्या शान्तहास्य वीर रसानां धूर्जटि विषयक रताभंगत्वात् रसवदलंकारः। अत्र सानन्दमिति हर्षाख्य भावस्य तत्रैवांगत्वात् प्रेयोऽलंकारोऽपि। स्रगधरावृत्तं तल्लक्षणं म्रभ्रयानां त्रयेण त्रिमुनिय यतियुता स्रगधरा कीर्ति तेयम् इति। आगे चौथा श्लोक कल।